अथ श्रीलक्ष्मीनारायणकवचम्। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रर्मास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादिश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमां बीजं पराशक्तेस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। विनियोगः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानं। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे इति ध्यानम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीर्जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं लं नं मं मे पातु लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातु नैऋत्यां निर्ऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येव तु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवता सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्योते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हसः हस हसः वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन्विजित्याशो कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। हसः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीर्जनार्दनः। नारायणाय बाहु मे पातु लक्ष्मी गदाग्रजः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात्। अं यं लं नं मं मे पातो लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातो नैऋत्यां निर्ऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येव तु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतो। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवता सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्योते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हसः हस हसः वह्निर्वतान् माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन्विजित्याशो कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। हसः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीर्जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं लं नं मं मे पातु लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातु नैऋत्यां निर्ऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवता सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्योते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हसः हस हसः वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन्विजित्याशो कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। हसः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीर्जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं शः पादौ सदा पातो मूलं लक्ष्मीसहस्रपात्। अं यं लं नं मं मे पातो लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातो नैऋत्यां निर्ऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येव तु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतो। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवता सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्योते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हसः हस हसः वहनेर्वतान् माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन्विजित्याशो कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातो लक्ष्मीविष्णुः समन्ततः। हसौः नेत्रैवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातो लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातो देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातो देवो लक्ष्मीर्जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात्। अं यं लं नं मं मे पातो लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातो नैऋत्यां निर्ऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येव तु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतो। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवता सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्योते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हसः हस हसः वहनेर्वतान माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः। आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन्विजित्याशो कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीर्जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं लं नं मं मे पातु लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातु नैऋत्यां निर्ऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवता सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्योते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हसः हस हसः वहनेर्वतान माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन्विजित्याशो कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः। हसः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मीदामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मीत्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीर्जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। उं ऊं ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु। नारायणाय नायकः। तं थं दं धं पातु चोरो नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानो ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं शः पादौ सदा पातो मूलं लक्ष्मी सहस्रपात्। अं यं लं नं मं मे पातो लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातो वह्निर्वह्नौ सदावतो। यमो मां दक्षिणे पातो नैऋत्यां निर्ऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतो। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः। सशूलाः सर्वदा पान्तो दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवता सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्योते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतो। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हसः हस हसः वहनेर्वतान माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां। दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन्विजित्याशो कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरोपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचम्। अथ श्रीशुक्रस्तोत्रम्। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभं। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदाम्बरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषनाकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः शुक्रमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानता। य इदं पठति स्तोत्रं भार्गवस्य महात्मना विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशया। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सना प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभं। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदाम्बरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषनाकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः शुक्रमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानता। य इदं पठति स्तोत्रं भार्गवस्य महात्मना विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशया। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सना प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभं। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदाम्बरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषनाकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः शुक्रमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः चतुर्विंशतिनामानि अष्टोत्तरशतं यथा। देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। य इदं पठति स्तोत्रं भार्गवस्य महात्मना विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सना प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभं। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात् तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदाम्बरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषनाकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः। शुक्रमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः। 24 नामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। य इदं पठति स्तोत्रं भार्गवस्य महात्मना विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सना प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभं रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभं। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात् तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदाम्बरः दैत्यसञ्जीवनो धीरो दैत्यनेतोषनाकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः। शुक्रमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः। 24 नामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। य इदं पठति स्तोत्रं भार्गवस्य महात्मना विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भृगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सना प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिं। श्रीशुक्रस्तोत्रं श्रीशुक्रार्पणमस्तु।